श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयामुदीरये। नष्टप्रायेषु भद्रेषु नित्यं भागवतं सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। हे कृष्णा करुणा सिन्धु दीनबन्धो जगत्पते गोपेशा गोपिका कान्ता राधाकान्ता नमोऽस्तुते। तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरि वृषभानुसुते देवी प्रणमामि हरिप्रिये। Bhagavad Gita shloka number 1.1। Dhritarashtra उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवा चैव हिमपूर्वकसञ्जय। 5.8। अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं या प्रयति स मद्भवं यति नष्ट यत्र संशया। उग्रं वीरं महाविष्णुं ज्वलं तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। तेषां 10.10। तेषां सततयुक्तानां भजतं प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तद् अहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। भक्त्या माम् अभिज्ञाति यवन्यश्चस्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तद् अनन्तरं। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। ओत्तारां यज्ञतपसं सर्वलोकमहेश्वरं सुधृतं सर्वभूतानां ज्ञात्वा मां शान्तिं गच्छति। जय राधा माधव कुञ्ज बिहारी, जय राधा माधव कुञ्ज बिहारी, जय गोपीजनवल्लभ गिरिवरधारी, जय गोपीजनवल्लभ गिरिवरधारी, जय राधा माधव कुञ्ज बिहारी। यशोदानन्दन व्रजरञ्जन, यशोदानन्दन व्रजरञ्जन यमुनतीरावनचारी, यमुनतीरावनचारी, जय राधा माधव कुञ्ज बिहारी, जय राधा माधव कुञ्ज बिहारी। महाप्रसादे गोविन्दे नाम ब्राणवे वैष्णवे गर्भपुर्यावती राजा विश्वासो नैव जायते। अशरीर अविद्याजाल जनेन्द्रियावतारका जीवे सागरे तार मध्ये जीवादि लोको मानस ताके जय सागर संसारे कृष्ण बड़ा दया हरि प्रसाद सय्यनामृत पाओ श्री राधा कृष्ण प्रेम श्री चैतन्य। जय श्री श्री राधा।